मूलनिवासिने प्रज्ञामेधादिसिद्धिदायिने मायिने नमः। दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः। रुद्राय शम्भवे। यः आसीत् अस्माभिः विचारितं तत् अनधीतवेदस्य तद्विचारः अनुपपत्तेः। अग्रे वक्ष्यमाणसूत्रेषु संस्कारपरामर्शा तदभावाभिलापात् च इति सूत्रव्याख्यानावसरे असंस्कृतानाम् अत्र अधिकारः नास्ति। तत्र पौर्वापर्ययोः अर्थज्ञानयोः अन्यथापि यदि शक्यते अर्थज्ञानं, यथा देवादिषु देवता विशुद्धसत्त्वप्रधानात् जन्मना प्रतिभादवेदार्थाः भवन्ति। गुरूणां कृते उपनयन गुरुकुलपास वेदाध्ययनादि नियमः न भवति। देवानां कृते विशुद्धसत्त्वात् ते जन्मना एव प्रतिभात वेदार्थाः भवन्ति। तेषाम् अत्र प्रसङ्गः नास्ति। तो भवतु नाम तादृशम् अध्ययनं, ततः केवलाध्ययनानन्तरं ब्रह्मविचार इति चेत् भवतु नाम तादृशम् अध्ययनं, तदनन्तरं तु धर्मविचारः, ब्रह्मविचारः न भवति। तत्र अर्थशब्दस्य वेदाध्ययनानन्तर्यम् अर्थ इति वक्तुं न शक्यते। धर्मविचारसाधारणकारणस्य च प्रथमं धर्मविचारप्रवर्तने विशेषपक्षपातप्रवृत्त्यभावात् प्रयुक्तस्य अधशब्दस्य अर्थेन भाव्यम् इति चेत् शिष्यप्रश्नानन्तर्यम् अर्थोऽस्तु। अथा तो धर्मं व्याख्यास्यामः इति सूत्रगता अथशब्दस्यात् अथशब्दस्य पूर्ववृत्तत्वं शिष्य प्रश्नस्य पूर्ववृत्तत्वं कणादसूत्रे स्वीकृतम् अस्ति। सही तदर्थतयैव तद्भाष्यकारादिभिर्व्याख्यातः। तद्भाष्यकारः अन्नं भट्ट वैशेषिकसूत्राणां भाष्यकारः कः खलु? अन्नं भट्टादिभिः एवं व्याख्यातम्। यहापि मीमांसाशास्त्रे गुरुशिष्यपरम्पराम् अविच्छेदेन अनुवर्तमानाम् आहुः साम्प्रदायिका। यथा कणादसूत्रे कणादानां तु कणादस्य शिवः, शिवात् कणादः, कणादात् इन्द्रः, न शिवात् इन्द्रः, इन्द्रात् कणादः ऋषि, एवं परंपरा वर्तते वैशेषिकानां। तो इहापि मीमांसाशास्त्रे गुरुशिष्यपरम्पराम् अविच्छेदेन अनुवर्तमानाम् आहुः साम्प्रदायिकाः। महेश्वर प्रजापति मीमांसां प्रोवाच। अत्रापि श्रूयताम् मीमांसा शास्त्रस्य प्रवर्तकत्वम् अपि महेश्वरस्यैव। प्रजापतिरिन्द्रायेन्द्रादित्याय आदिनेत्या इंद्र आदित्याय इत्यादिना इत्याशंक्य अर्थशब्दस्य सूत्रकृत विवक्षितम् अर्थं प्रदर्शयन् ब्रह्मविचार प्राथम्यशंकां प्रतिक्षेपति प्रथमत इति। अयमाशयः सूत्रकार व्यवहार सामर्थ्यात् यत्तु पूर्वकृतम् अवगन्तुं शक्यं तदा आनन्तर्यम् अथशब्देन विवक्षितम् इति व्याख्यातुम् उचितम्। निर्युक्तिकोपदेशमात्र गम्यव्यापारानन्तर्यं विवक्षितम् इति व्याख्यानं तु सूत्रकारस्य यैव कौशलाविष्करणम्। सूत्रकारस्य कौशलस्याविष्करणं निर्युक्तिकोपदेशमात्रगम्यं यत् व्यापारार्थः यद् भवति निर्युक्तिकोपदेशमात्रगम्यं शब्द यत् पुरा स्वरसतः यस्य अर्थावगतिः भवति स्वारस्येन यत् प्रतीयते तत्र युक्त्यादीनां तत्र अवकाशः प्रयोजनं नास्ति।
प्रथमतः अयमाशयः सूत्रकार व्यवहार सामर्थ्याद् यत्तु पूर्ववृत्तम् अवगन्तुं शक्यं तदानन्तरम् अथशब्देन विवक्षितम् इति व्याख्यातुम् उचितम्। निर्युक्तिक तत्र अथशब्देन आनन्तर्यम् अथशब्देन विवक्षितं व्याख्यातुम् उचितम्। नियुक्तिकोपदेशमात्रगम्य व्यापार आनन्तर्यं विवक्षितम् इति व्याख्यानं तु सूत्रकारस्य एव कौशल आविष्करणम्। व्याख्यानं सूत्रकारस्य एव कौशलाविष्करणं न चात्र शिष्यप्रश्नः पूर्ववृत्तो अस्ति इत्यत्र ज्ञापकः। कश्चित् उत्तरत्र सूत्रकार व्यवहारो अस्ति, न चात्र शिष्यप्रश्नः पूर्ववृत्तो अस्ति इति वैशेषिकादिवत् इत्यस्य ज्ञापकः। कश्चित् उत्तरत्र सूत्रकार व्यवहारो अस्ति, अस्ति तु वेदाध्ययनं पूर्ववृत्तम् इति अत्र ज्ञापकः तद्व्यवहारः। यत् अनधीतवेदस्य तद्विचारानुपत्ति इत्यनेन वेदाध्ययनस्य पूर्ववृत्तत्वं ज्ञापकव्यवहारः। ज्ञापकः तद्व्यवहारः ज्ञापकः अनेन ज्ञायते यत् वेदाध्ययनस्य पूर्ववृत्तत्वम् अस्ति एव तावत्। सहि धर्मविचारं प्रतिज्ञाय विचार्ये धर्मे वेदमेव प्रमाणम् आह चोदनालक्षणोऽर्थो सही धर्म विचार प्रतिज्ञाय विचार्ये धर्मे। अत्र भवतु नाम तादृशम् अध्ययनं, तादृशम् अध्ययनम् अर्थ विचारादि पर्यवसेयम् अध्ययनं भवतु नाम, तदनन्तरं तु धर्मविचारः भवति। तस्य तदसिद्धौ सिद्ध्यभावात्। यदि धर्मविचारः न भवति, न सिद्ध्यति अध्ययनेन, तस्य अध्ययनं न सिद्धम्। सही धर्म विचारं प्रतिज्ञाय विचार्ये धर्मे वेदमेव प्रमाणम् चोदनालक्षणोऽर्थो धर्म इति। अत्र प्रतिज्ञायमानो धर्मविचारो वेदार्थ विचारात्मक इति स एव स्वकारणत्वेन अध्ययनस्य पूर्ववृत्तस्य ज्ञापकः। स्पष्टं भवति? ज्ञायमानो धर्मविचारो वेदार्थविचारात्मक इति स एव स्वकारणत्वेन अध्ययनस्य पूर्ववृत्तस्य ज्ञापकः। स एव धर्मविचारः। स एव इति पदेन धर्मविचारः विप्रेतम्। यद्यपि ब्रह्मविचारसाधारणम् इदं कारणम्, इदम् अध्ययनं धर्मविचारकारणं, साधारणं धर्मविचारकारणं ब्रह्मविचारकारणं च वर्तते। तथापि विरक्ताविरक्तसाधारण्येन सर्वेषाम् आवश्यकं परमानुष्ठानम् तदपेक्षितो धर्मविचार एव प्रथमं प्राप्नोति। अत्र तदनन्तरं धर्मविचार धर्म वेदाध्ययनानन्तरं कर्मानुष्ठानम् आवश्यकम्। तथापि विरक्त अविरक्तसाधारण्येन तेषां मते, श्रीकंठाचार्य मते और अपय्य दीक्षित शिवार्कमणिदीपिकाकारस्य मते विरक्तेन अपि करणीयं धर्मानुष्ठानम् और अविरक्तेन अपि कर्मानुष्ठानम् अवश्यमेव विधेयम्। अत्र तु कर्मणा बध्यते जन्तु विद्यया च प्रमुच्यते तस्मात् कर्म न कुर्वन्ति यतयः पारदर्शिनः यद्वा यदि वेतरथा। ब्रह्म कर्म अनुष्ठानोपयोगी गृहस्थाश्रम इति कृत्यम् अतिलङ्घ्यते अन्त्याश्रमे प्रविशन्ति विरक्ताः। अविरक्तास्तु अज्ञाधान दार परिग्रह पूर्वकं कर्म अनुतिष्ठन्त्येव। तदपेक्षितो धर्म विचार एव प्रथमं प्राप्नोति। अतएव अनया रीत्या यतो हि विरक्ता विरक्त असाधारणेन कर्मानुष्ठानम् अपरिहार्यं तर्हि ब्रह्मविचारस्य अध्ययनस्य पूर्ववृत्तं भवति धर्मविचारस्य। धर्मविचार एव प्रथमं प्राप्नोति। अस्माकं भाष्येपि एवं लिखितं। समरीच्यादीन् तस्य स्थितिं चिकीर्षो मरीचान् सृष्ट्वा अग्रे प्रजापतीन् धर्मं ग्राहयामास वेदोक्तम्। द्विधो हि वैदिको धर्मः प्रवृत्तिलक्षणः निवृत्तिलक्षणश्च।
प्रवृत्तिलक्षणधर्मः ऋषीणां भवति तत्र दारपरिग्रहपूर्वकम् अग्न्याधानपूर्वकं दर्शपूर्णमासाभ्यं यजेत् इत्यादिवत् तत्र भवति यज्ञादिरेव धर्मः। विरक्तानां किन्तु विरक्तानां धर्मः किं भवति? एष पुंसां परो धर्म यद् योगेनात्मदर्शनम् इति स्मार्तम्। ततः सनकादीन् उत्पाद्य निवृत्तिलक्षणं धर्मं ग्राहयामास। द्विविधो हि धर्मः वेदोक्तम्, अर्थात वेदोक्तं निवृत्तिलक्षणं धर्मः, प्रवृत्तिलक्षणः धर्मश्च वेदोक्तम् एव। एतेषां शैव सिद्धान्ते दत्ताविरक्तसाधारणेन सर्वेषाम् अपि आवश्यकं कर्मानुष्ठानं तदपेक्षितो धनुविचारे एव प्रथमं प्राप्नोति। न हि वेदाध्ययनात् पूर्वं धनुविचारे नियमविध्युल्लङ्घनदोषः तो अत्र पुरा अस्य आसीत् यः पठितं वा अस्माभिः ये सन्ध्यावन्दनादौ तत्र धर्मविचार तत्र अर्थ इत्यादीनां ज्ञानात् पूर्वमपि अनुष्ठेये सन्ध्यावन्दनादीनां तत्र धर्मविचारात् पूर्वमपि तस्य अनुष्ठानं शक्यते। यः अधीतमासीत् किम्? अच्छा, किं तर्हि तद् यदनन्तरम् अस्य आरम्भः तन्न उच्यते। तद् यदनन्तरम् अस्य आरम्भः अध्ययनं तावत् न तथा भूतं पूर्ववृत्तम् इत्युक्तम् ब्रह्मविचारे। धर्मविचारे अस्ति एव ब्रह्मविचारे नियतसामग्रीरूपं किञ्चित् पूर्ववृत्तम् अपेक्ष्य नियतसामग्रीरूप नाम समाधि विवेक वैराग्य इत्यादि किंचित पूर्ववृत्तम अपेक्ष्य तदानन्तर्यम् अधशब्दार्थतया परिग्राह्यम् आनन्तर्यम् अधशब्दार्थतया परिग्राह्यम् इत्युक्तम्। अध्ययनं तावत् न तथा भूतं पूर्ववृत्तम् इत्युक्तम् केषाञ्चित् मते। किं तर्हि तद् यदनन्तरम् अस्यारम्भः तन्नोच्यते। तन्नोच्यते चेत् प्रतिज्ञातं तदानन्तर्यत्वम् अधशब्दस्य हीयेत। तो यस्य अनन्तरं ब्रह्मविचारः आरभ्यते किमपि वक्तव्यं तद्विषयं। यदि न उच्यते तो यत् प्रतिज्ञातम् अधशब्दस्य आनन्तार्यर्थत्वं हीयेत। तस्य आनन्तर्यार्थमेव अधशब्दस्य नावशिष्येत। अगत्य तस्य शिष्य आनन्तर्यार्थत्वम् अङ्गीकाराद्यर्थत्वं वा परिग्राह्यं स्यात् इति पृच्छति तर्हि इति अग्रे पृच्छतां। तर्हि किमनन्तरस्य आरम्भः भवता मूलं पठ्यते भवता भाष्यं मूलभाष्यं पठ्यते। तर्हि किमनन्तरमस्य आरम्भः धर्मविचारानन्तरं कथं न वयं धर्म ब्रह्मविचाररूपयोः शास्त्रयोः अत्यन्त भेदवादिनः किन्तु एकत्ववादिनः धर्म ब्रह्मणोः आराधनाराध्यभूतयोः प्रतिपादकम्। अथातो धर्मजिज्ञासेति आरभ्य अनावृत्तिशब्दात् एतावत्पर्यन्तम् एकमेव शास्त्रम्। इमे श्रीकण्ठाचार्यमते मीमांसाद्वयं न भवति, मीमांसामात्रं भवति। न वयं धर्मविचाररूपयोः शास्त्रयोः अत्यन्तभेदवादिनः। तदत्यन्तभेदवादिनः इति किञ्चित् भेदस्तु वर्तते। धर्मविचारस्य धर्मेण ब्रह्मणः आराधना क्रियते। आराध्यः ब्रह्म और आराधना धर्म। तो आराधनाया प्रतिपादकत्वं धर्मविचारः ब्रह्मणः आराध्य प्रतिपादकं ब्रह्म जिज्ञासा अर्थात ब्रह्मविचारः। अतः येषाम् अन्येपि विशिष्टाद्वैती मन्ये उभयोः ऐक्यम् एव मन्यते।
येषां मीमांसाशास्त्रम् अथा तो धर्मजिज्ञासा इत्यादि आरभ्य शब्दात् इति एतावत् पर्यन्तम् एकमेव शास्त्रम्। शास्त्रलक्षणं किं भवति? शास्त्रलक्षणं येषां मतं किञ्चित् परमततयापि केचित्सु स्थलेषु येषां मतं ऊहनीयम्। यदि एकमेव शास्त्रं तर्हि एकप्रयोजनोपनिबद्धत्वं स्यात्। एकप्रयोजनोपनिबद्धम् प्रतिपादकं सप्तलक्षणानि सन्ति शास्त्राणाम्। एकप्रयोजनोपनिबद्धम् अशेषार्थप्रतिपादकं शास्त्रम नाम एक प्रयोजनोपनिबद्ध अशेषार्थ प्रतिपादकम लोक अनधिगतार्थ ज्ञापकम और प्रवृत्ति निवृत्तिश्च पुंसाम ये शास्त्रम नाम हितशासकम एक प्रयोजनोपनिबद्ध अशेषार्थ प्रतिपादकम। एक प्रयोजनोपनिबद्धत्वम् अत्र बाध्यते। धर्म जिज्ञासा इति प्रयोजनम् उद्दिश्य अंतराले अंतरापतितं ब्रह्म जिज्ञासा तो ब्रह्म जिज्ञासा इत्यपि अंतरे मध्ये वर्तते सर्वान्ते च अनावृत्तिः शब्दात् इति। अनावृत्तिः नाम मोक्षः। धर्म जिज्ञासाम् आरभ्य मोक्षे पर्यवसेयं शास्त्रम् एकं भवितुं न शक्नोति। किन्तु तथापि केषाञ्चित् परम्परायां यथा इदानीं विशिष्टात् ये पूर्वं येषां भाष्यकालुष्यम् इति प्रत्याक्षेपति श्रीकण्ठाचार्यः ते मन्ये बोधायन प्रवृत्तयः आसन्। तेषां मतम् आदाय अद्य इदानीं केषाञ्चित् मते यथा ताण्ड्यब्राह्मणं, ताण्ड्यमहाब्राह्मणे किं भवति? ताण्ड्यब्राह्मणं छान्दोग्योपनिषत् आहत्य अस्य नाम ताण्ड्यमहाब्राह्मणं भवति। तदैव शतपथब्राह्मणं बृहदारण्यकं केषाञ्चित् मते ये भाष्यकारेण महीधर उभट्ट प्रभृतिभिः उभयोः एकमुष्टम् एव येषां भाष्यं कृतं, पृथक् पृथक् न कृतम्। केचित्सु स्थलेषु पौर्वापर्यम् अपि येषु सङ्गतिः वर्तते। यथा भवति यस्तद्वेदो भयं सः एकेन मृत्युं तीर्त्वा अपरेण अमृतमश्नुते सम्भूतिं च विनाशं च यस्तद्वेदो भयं सः सम्भूतिं च विनाशं च यस्तद्वेदो भयं सः सम्भूत्या असम्भूत्या मृत्युं तीर्त्वा असम्भूत्या मृतमश्नुते। अत्र सम्भूति इत्यस्य अर्थः भवति येषां कर्मणां फलं भवति। ते सम्भवः अन्यदाहुरसम्भवात् अन्यदेवाहुरसम्भवात् इति सुष्ठुमतिहिराणामेन स्तद्व्याचचक्षिरे भवति। यदि आहत्य येषाम् अर्थः पर्यालोच्यते तर्हि सम्भूतिः सम्भवः इत्यादि पदानाम् अर्थः ब्राह्मणग्रन्थेषु यथा लिखितं तथा ऊहितव्यम्, न तु यथा शाङ्करभाष्ये सम्भवः न प्रकृतिः अन्यदेवाहुरसम्भवात् इति सुश्रुमधीरणम् इत्यादिवत् येषाम् उभयोः मीमांसाद्वयोः एकशास्त्रम् इति मन्वानाः केचन सम्प्रदायाः आसन्। इदानीं ते न सन्ति। येषां श्रीकण्ठाचार्याणां पूर्ववर्तिनः केचन सम्प्रदायाः अभूवन्। अच्छा, धर्म प्रतिपादकस्यापि वेदभागस्य तत्समाराध्ये ब्रह्मण्येव महातात्पर्यम्। अच्छा, अत्र किम् आराध्य आराधन इति भेदेन
आराध्याराधनभेदेन आराध्याराधनभेदेन आराध्यः भवति धर्मस्य विषयः, आराधना भवति, आराध्यः भवति ब्रह्मविचारस्य विषयः, आराधना आराधना भवति धर्म कर्म ब्रह्म धर्मविचारस्य विषयः। एवम् अत एव सर्वे वेदा यत् पदमामनन्ति इति ब्रह्मणः सर्ववेदप्रतिपाद्यत्वं श्रूयते। ततश्च तद्व्याख्यानरूपयोर्विचारशास्त्रयोरपि महातात्पर्यविषयैक अर्थपर्यवसायित्वात् युक्तम् ऐकशास्त्रम् कर्तृभेदेऽपि वामनजयादिवृत्त्योः अच्छा वामनजयादित्यवृत्त्योः कस्य वामनजयादित्यवृत्त्योः तद्दर्शनात् ब्रह्मविचारशास्त्रे परं जैमिनेर्मुख्यत्वात् इत्यादिषु जैमिनेः पूर्वपक्षित्वेपि तत्र पूर्वपक्षितार्थानां मदप्रणीते तत्प्रणीते धर्मविचारशास्त्रे निवेशेन अभावेन तदेकग्रन्थतया ब्रह्मविचारशास्त्र विरचनोपपत्तेः। तो कर्तृभेदेऽपि तत्र एकस्य आनन्तर्य कर्तृभेदे न भविष्यति, तत्र कर्मभेदः भविष्यति। कर्तृभेदः इत्यादिषु जैमिनेः पूर्वपक्षित्वेपि तत्र पूर्वपक्षितार्थानां नीते धर्मविचारशास्त्रे निवेशनाभावे जैमिनेः पूर्वपक्षित्वेपि अनर्थक्यमतर्थानाम् आम्नायस्य क्रियार्थत्वात् तत्र ब्रह्मविचारस्य तत्र ब्रह्मविचारस्य तत्र ब्रह्मविचारः न स्वीकृतः, ब्रह्मविचार एव तावत् भवति। तत्प्रणीते जैमिनी प्रणीते धर्मविचारशास्त्रे निवेशनाभावेन तदेकग्रन्थतया ब्रह्मविचारशास्त्रविरचनोपपत्तेः। यदि कश्चित् आम्नायस्य क्रियार्थत्वात् अनर्थक्यमतदर्थानाम् इति प्रतिज्ञाय पुनः ब्रह्मविचारमारभेत तस्मिन्नेव शास्त्रे तत्र एकप्रयोजनोपनिबद्धत्वम् इत्यस्य हानिः भविष्यति, शास्त्रलक्षणस्य हानिर्भविष्यति। अग्रे ब्रह्मविचारयोः ब्रह्मैकपर्यवसायित्वेन एकशास्त्रे मध्ये एकशास्त्र्ये मध्ये कोऽयं अथातोर्वजिज्ञासा इत्यारम्भः। विचारद्वय साधारणीयं प्रतिज्ञा कदाचित् ब्रह्मजिज्ञासा धर्मजिज्ञासा इति विचारद्वय साधारणीयं प्रतिज्ञा इति न वक्तव्यं। धर्मविचारस्तु ब्रह्मज्ञानसाधनविशेषतया विशेषविषयतया ब्रह्मविचारस्य एव साधनाध्याये कर्तव्योऽपि बहुवक्तव्यसद्भावात् पृथक् कृत्य प्रपञ्चित इति। साधनाध्याये चतुर्थे तृतीये अध्याये ब्रह्मविचारः कथं कर्तव्यम् इत्यस्य निरूपणं भवति। तद्धर्म एव मोक्षपर्यवसेयः धर्मः, मोक्षधर्मः साधनाध्याये वर्तते। अस्य अनेनापि अस्य पृथक् किं पृथक् अस्य पृथक् कृत्य अस्य प्रपञ्चः न सिद्ध्यति। तथा सत्यथ शब्दस्तथा सति अधशब्दस्य धर्मावबोधनान्तर्यार्थत्व अनुपत्तेः धर्मावबोधनार्थत्व अनुपपत्तिः अधशब्दस्य नहि धर्मविचारेण धर्मम् अवबुद्ध्य तदनन्तरं ब्रह्मविचारानुगतो ब्रह्मविचारानुगतो ब्रह्मविचारः कर्तव्येति प्रतिज्ञा संगच्छत इत्याशक्याः तत्राथ पठ्यताम् तत्राथ
भाष्ये दिवादिवान्तर अग्रिमे पृष्ठे भविष्यति तत्र किन्तु दिवावत् आचार्य प्रथमत तत्र मिथ्यासंख्याः तत्र अथातशेषलक्षणः मिथ्याति अथातशेषलक्षणम् इत्यादिवत् अवान्तरपरिच्छेदार्थोऽयम् अथातो ब्रह्मजिज्ञासा इत्यारभ्य अथवा धर्मस्य अस्य एका पंक्तिः भवति तत्र अथातशेषलक्षणम् इत्यादिवत् अवान्तरपरिशेषार्थोऽयम् अथातो ब्रह्मजिज्ञासा परिच्छेदार्थो न तु परिशेषात् अवान्तरपरिच्छेदार्थः अवान्तरपरिच्छेदार्थोऽयम् अथातो यथा धर्मविचारशास्त्रस्य एव प्रथमाध्यायद्वयेन कृतं वेदप्रामाण्य कर्मभेदप्रामाण्यसाधनम् उपजीव्य अथातः शेषलक्ष्याध्याय आरम्भगतसूत्रे तृतीयाध्यायारम्भगतसूत्रे सूत्रेण अवशिष्ट दशाध्यायी कर्तव्यविचाराणां प्रतिज्ञा क्रियते द्विलक्षिण्याः परं शिष्टं यावत् किञ्चन लक्षणं तत्सर्वं वक्तुम् आरब्धम् अथाशेषलक्षणम् इति वार्तिकोक्तेः वार्तिके किं लिखितम् अग्रे पठितं तथा पूर्वतन्त्रेण कृतं धर्मविचारम् उपजीव्य अथातो जन्मजिज्ञासेति सूत्रेण उत्तरचतुरध्यायी कर्तव्यविचारप्रतिज्ञा क्रियते इत्यर्थः। अत्र अयम् आशयः। ब्रह्मजिज्ञासा सूत्रे ब्रह्मविचारानुगतो ब्रह्मविचारो न प्रतिज्ञायते किन्तु अविदितब्रह्मणामपि यदनुष्ठानात् शास्त्रोक्तं किञ्चित् फलं सिद्ध्यति तद्धर्माख्यं विषयम् अग्निहोत्रादिकं यो वा एतदक्षरं गार्ग्यविदित्वा अस्मिन् लोके जुहोति यजते तपस्तप्यते बहूनि वर्षसहस्राण्यन्त देव वर्षसहस्राणि अन्तवदेवास्य तद्भवति इति इत्यन्तवत् स्वर्गादिफलसाधनत्वेन श्रुतं परित्यज्य ज्ञानवैराग्यसाधनेन मोक्षफलेन च सहितस्य ब्रह्मणो विचारः प्रतिज्ञायते। एतावता शास्त्रैक्यम् एकमेव शास्त्रम् इति समर्थितम्। सो ज्ञानवैराग्यादि साधनेन मोक्षफलेन च सहितस्य ब्रह्मणो विचारः प्रतिज्ञायते इति तत्र यो वा एतदक्षरं गार्ग्यविद्या अस्य पूर्वं ब्रह्मविचारानुगतो ब्रह्मविचारो न प्रतिज्ञायते। ब्रह्मजिज्ञासा सूत्रे धर्मविचारानुगतो ब्रह्मविचारः न प्रतिज्ञायते किन्तु अवदित तत्र ब्रह्मविचारः भवति। ब्रह्मा कति आसनेभ्यः ये दर्भः कति दर्भेण निर्मीयते दिवाकर महाभाग? ब्रह्मस्थली ब्रह्मोदनम ब्रह्मणः मुखम् अवलोक्य तादृशः ब्रह्मविचारः भवति मीमांसकानां। अच्छा ये इतः पठ्यताम्। किंचित फलं सिद्ध्यति तद्धर्माख्यं विषयं यो वा एतदक्षरं गार्ग्यविदित्वा अस्मात् लोकात् प्रैति सकृपणः। यो वा एतदक्षरं गार्ग्यविदित्वा अस्मिन् लोके जुहोति यजते तपस्तप्यते बहूनि वर्षसहस्राण्यन्तवदेवास्य तद्भवति।
इत्यन्तत्ववत् स्वर्गादिफलसाधनत्वेन श्रुतं परित्यज्य ज्ञानवैराग्य साधनेन मोक्षफलेन च सहितस्य ब्रह्मणो विचारः प्रतिज्ञायते। तत्र अत अल्पस्थिरफलाग्निहोत्रादिधर्मावबोधनानन्तरं विवेकवैराग्यादिसम्पन्नेन आनन्दर्येण अनन्तस्थिरफलब्रह्मावबोधसिद्धये तद्विचार कर्तव्य इति प्रतिज्ञा युज्यते एव। अनंत स्थिर, अच्छा अनंत स्थिर, आनंतर्यम नहीं, अनंत स्थिर ब्रह्म विचार ब्रह्म स्थिर ब्रह्म फल अवसिद्धये तद विचार कर्तव्य इति प्रतिज्ञा युज्यते एव। तो स्वर्गादिफल साधनत्वेन श्रुतं परित्यज्य ज्ञान वैराग्यादि साधनेन मोक्षफलेन च सहितस्य ब्रह्मणो विचारः प्रतिज्ञायते। अतो अल्पस्थिर फलाग्निहोत्रादि धर्मावबोधनानन्तरं विवेक वैराग्य संपयेन अंतस्थिर फल ब्रह्मावबोध सिद्धे तद्विचारः कर्तव्यति प्रतिज्ञा युज्यते एव। यदि अपि पूर्वतंत्रारंभे दशलक्षणी साधारण धर्म विचार प्रतिज्ञातवत् धर्म ब्रह्म दशलक्षणी द्वादशलक्षणी मीमांसा द्वादशलक्षणी भवति। द्वादशलक्षणी तो द्विलक्षणी दशलक्षणी इति द्वादशलक्षणी धर्म साधारण धर्म विचार प्रतिज्ञावत् धर्म ब्रह्म विचारो भयानुगत ब्रह्म विचार प्रतिज्ञा न दृश्यते न च अथातो ब्रह्म जिज्ञासयति अनेनैव सूत्रेण सापि प्रतिज्ञा लभ्यते। धर्म शब्दस्य अलौकिक श्रेयस्साधन सामान्यवाचिनः सिद्ध साध्य साधारणस्य साध्य रूपाग्निहोत्रादि परत्ववत् सिद्ध रूप ब्रह्म परत्वस्य उपपत्तेः इति वाच्यम्। न च अथातो धर्म जिज्ञासा इति सूत्रेण सापि प्रतिज्ञा लभ्यते। धर्म विचारो वयानुगत ब्रह्म विचार प्रतिज्ञा अथातो धर्म जिज्ञासा इत्यनेन सूत्रेण सा प्रतिज्ञा न लभ्यते। कथं न लभ्यते? धर्म शब्दस्य अलौकिक श्रेयस साधन सामान्य वाचिनः अलौकिक श्रेयस साधन सामान्य वाचिनः धर्म शब्दस्य सिद्ध साधारणस्य साध्य रूप अग्निहोत्रादि परत्ववत् सिद्ध रूप ब्रह्म परत्वस्य उपपत्तिरिति इति वाच्यम्। अच्छा इति वाच्यम्। धर्म शब्द सिद्ध साधारणस्य धर्म शब्दस्य अलौकिक श्रेयस साधन सामान्यवाचिनः साध्य रूप अग्निहोत्रादि परत्व सिद्ध रूप ब्रह्म परत्वस्य उपपत्तेरिति वाच्यम्। ततो वह एवं सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् इति गीतासु वर्तते। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। साध्य रूप अग्निहोत्रादि परत्व सिद्ध अग्निरूपादि परत्ववत् सिद्ध रूप ब्रह्म परत्वस्य अपि उपपत्तेरिति वाच्यम्। साध्य धर्म विचार मात्रे प्रवृत्तेन जैमिनिना प्रणीतस्य सूत्रस्य तथा व्याख्यानायोगात्। किन्तु अत्र केवलं साध्य धर्म विचार जैमिनिना केवलं साध्य धर्म विचार मात्रम् अत्र विहितम्। तेन तत्र तथा व्याख्यान योगात् पुरा यद् व्याख्यान अयोगात् तद् न शक्यते। साध्य रूप अग्निहोत्रादीनां सिद्ध रूप परब्रह्म परत्वस्य अपि व्याख्यान योगात्। कथं? भव्यो हि धर्मः पुरुष व्यापार तंत्रः भूतं ब्रह्म पुरुष व्यापारा तंत्रः। उभयोः प्रवृत्ति निमित्त भेदात् उभयोः एकस्मिन्नेव स्थले विचार्यत्वं न शक्यते। वादिना एवं प्रतिज्ञाते। तथात्वे न हि जैमिनी ब्रह्म विचारोऽपि कर्तव्य इत्यपि संदेहः अस्ति। चेत् जैमिनी प्रथमेव सूत्रे अथातो धर्म ब्रह्म जिज्ञासा इत्यादिवत् किमपि सूत्रम् अप्रणयिष्यत्।
कथं ब्रह्मविचारो कर्तव्य इत्यभिसन्धिः जैमिनेर्नास्ति। प्रणेतव्यत्वापत्ते ब्रह्मसूत्राणापि तेनैव प्रणेतत्वापत्ते। तो भिन्नकर्तृत्वमपि अत्र येषां दुर्बलः पक्षः। यदि एककर्तृत्वं स्यात् तर्हि तु वरम् एवं स्यात्। उभयोः भिन्नकर्तृत्वात् और तथात्वे ब्रह्मसूत्राणामपि तेनैव प्रणीतव्यापत्ते। यः खलु जैमिनिः साध्यधर्मविचारार्थं द्वादशाध्यायीं प्रणीय तत्र विचारितोऽपि कियानंशो अस्ति इत्यालोच्य तद्विचारार्थं पुनः संकर्षणाख्यां चतुराध्यायीं प्रणीनाय संकर्षण रूप काचित् ये मिलति न संकर्षण चतुराध्यायी संकर्षण संहिता इदानीं प्राप्तं न वा? साध्यधर्म विचारार्थं द्वादशाध्यायीं प्रणीय तत्र विचारितोऽपि अविचारितोऽपि ज्ञानंशो अस्ति इत्यालोच्य तद्विषये अस्य मन्ये परिशिष्टः जैमिनी मीमांसा शास्त्र पूर्व मीमांसायाः परिशिष्टः संकर्षण संहिता भविष्यति। स कथं ब्रह्मविचारो अपि कर्तव्य इति अभिसन्धि सदभावे तदार्थान्यपि सूत्राणि न प्रणीत। भगवान् बादरायणस्तु जैमिनिना कृतं साध्यधर्ममात्र विचारात्मकं शास्त्रं दृष्ट्वा तद्ब्रह्मपर्यन्तं वक्त्रतात्पर्याभावेऽपि वस्तुतः सर्वकर्माराध्ये तस्मिन् विरोधात् पर्यवसातुमर्हति तस्मिन् विरोधात् पर्यवसातुमर्हति इत्यालोच्य आलोच्य तदैकशास्त्रेण तत्संहितामेव अथातो ब्रह्मजिज्ञासा इत्यादि सूत्रसन्दर्भं प्रणिनाय इति युज्यते। धर्मजिज्ञासा इत्यादि आरभ्य अनावृत्ति शब्दात् इति एकं शास्त्रं तत्र द्वितीया अत्र अस्मिन् विषये द्वितीया विप्रतिपत्तिः वर्तते। स एव भगवान् बादरायणः अत्र श्रीचरणाः जैमिनी एव पूर्वकृतं नियमतस्तु ब्रह्मसूत्राणाम् आदौ रचना अभूत् किन्तु तत्र इति जैमिनिः अत्र जैमिनी इति जैमिनी मतम् अपि तत्र उदाहरितं केचित्सु सूत्रेषु। अतएव लिखिते अत्र भगवान् बादरायणस्य जैमिनिना कृतं साध्यधर्ममात्र विचारात्मकं शास्त्रं जैमिनी शिष्यः आसीत्। अस्माकं मते जैमिनी शिष्यः आसीत्। जैमिनी शिष्यः आसीत्। पैलः सुमन्तुः वैशम्पायनः जैमिनी। जैमिनिना कृतं साध्यधर्ममात्र विचारात्मकं शास्त्रं दृष्ट्वा तद्ब्रह्मपर्यन्तं वक्त्रतात्पर्याभावेऽपि वस्तुतः सर्वकर्माराध्ये तस्मिन् विरोधात् पर्यवसातुम् अर्हति इति आलोच्य ऐकशास्त्राख्येन तत्संहितामेव अथातो ब्रह्मजिज्ञासा इत्यादि सूत्रसन्दर्भं प्रणिनाय इति। तो अत्र भिन्नकर्तृत्वेपि अयं पक्षः दुर्बलः। अतो जैमिनीयं माद्यसूत्रं विचारद्वयानुगत ब्रह्मविचारप्रतिज्ञार्थं न भवति एव। तथापि विचारद्वयासाधारणप्रतिज्ञाद्वये कृते तदुभयानुगत साधारणार्थक प्रतिज्ञार्थात् लभ्यत इति विचार्ये विचारद्वयानुगत ब्रह्मविचारप्रतिज्ञार्थं न भवत्येव। तथापि विचारद्वय असाधारणप्रतिज्ञाद्वये तत्र असाधारणप्रतिज्ञाद्वये किं भवति? अथ इति उभयोः अत्र भवति स्वाध्यायानन्तर्यं तु स्वाध्यायानन्तर्यं वेद अध्ययनं यावत्तु उभयत्र सामान्यम्।
न संभवति परस्परविरुद्धार्थत्वात् तदुभय अनुगत साधारण असाधारण असाधारण अर्थक प्रतिज्ञा अर्थात् लभ्यत इति जैमिनी सूत्रारंभे तदर्थस्य सूत्रस्य अभावेन न किंचित वैकल्यम्। ये अस्य पक्षः सिद्धान्तिनः पक्षः। ननु जैमिनी प्रणीतयोर्धर्म ब्रह्म विचार शास्त्रयोः ब्रह्मविचारशास्त्रयोः ऐक्यशास्त्र्यं न संभवति परस्परविरुद्धार्थत्वात्। तथा हि जैमिनिना तावत् आम्नायस्य क्रियार्थत्वात् अनर्थक्यमदर्थानां तस्मात् अनित्यम् उच्यते इति सूत्रेण अर्थवादादीनाम् अक्रियार्थत्वेन नानर्थक्यं पूर्वपक्षीकृत्य सूत्रेण अर्थवादादीनाम् अक्रियार्थत्वेन अनर्थक्यं पूर्वपक्षीकृत्य विधिना एकवाक्यत्वात् स्तुत्यर्थेन विधिना स्युः इति सूत्रेण विधिकवाक्यतया क्रियार्थत्वोपपादनेनैव तेषाम् अनर्थक्यं परिहृतम्। तत्र केषाञ्चित् भट्टानां प्रभाकराणां मते एवं नास्ति। तेषां मते जैमिनिनः आदौ क्रियार्थत्वात् अनर्थक्यं तदर्थानां तत्र अर्थवादादीनाम् अक्रियार्थत्वेन अनर्थक्यम्। आम्नायस्य तत्र आम्नाय इति पदः आम्नाय इति पदस्य संगति यत्र न लगति। अस्य प्राभाकराणां मते एवं भवति सूत्रेण अर्थवादादीनाम् अक्रियार्थत्वेन अनर्थक्यम्। विधिना तु एकवाक्यत्वात् स्तुत्यर्थेन विधिना इति सूत्रेण विधेयकवाक्यता क्रियार्थत्वोपपादनेनैव तेषाम् अनर्थक्यं परिहृतम्। तेषां ये केवलं स्तुत्यर्थं किम् एकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः। भगवता बादरायणेन तु शास्त्रयोनित्वादिसूत्रेण ब्रह्मणि वेदान्तानां प्रामाण्यं प्रतिज्ञाय तत्त्वसमन्वयादिसूत्रेण अक्रियारूपे ब्रह्मणि कथं तेषां प्रामाण्यम् इत्याशङ्काम् आम्नायस्य क्रियार्थत्वनियमं तिरस्कृत्य सर्वत्र यत्किञ्चित् उपासना विधि अनुवितानाम् अपि ब्रह्म प्रतिपादक वेदान्ता शब्दानां ब्रह्मणि प्रामाण्यं समर्थितम्। स्पष्टं जातम्? न च वाच्यं स्वयं पुरुषार्थ विरहिणां सिद्धपरवाक्यानां क्रियाविशेषत्वाभिप्रायं विधिशेषतया प्रामाण्य समर्थनम्। क्रियाविशेषत्वाभिप्रायं विधिशेषतया प्रामाण्य समर्थनं भवति इति न वाच्यम्। सिद्धपरवाक्यानां पुरुषार्थ विरहिणां तत्र पुरुषार्थः तत्र न भवति। अतः स्वयं पुरुषार्थ पर्यवसायिनां वेदान्तानां ब्रह्मणि स्वातन्त्र्येण प्रामाण्य समर्थनेपि न तद्विरुध्यत इति जन्म दुःखेन संभवः। ये अस्य पूर्वं ये वाक्यं स्पष्टं जातं। स्वातन्त्र्येण प्रामाण्यं समर्थितं वेदान्तानां। वेदान्तानां ब्रह्मणि स्वातन्त्र्येण प्रामाण्य समर्थनेपि न तद्विरुध्यत। स्वयं पुरुषार्थ पर्यवसायिनां तत्र पुरुषार्थ विरहिणां सिद्धपरत्ववाक्यानां क्रियाविशेषत्वाभिप्रायेण विधिशेषतया प्रामाण्य समर्थनं कृतम् इति न वक्तव्यम्। अतः स्वयं पुरुषार्थ पर्यवसायिनां वेदान्तानां ब्रह्मणि स्वयं सिद्ध इति अर्थः। स्वातन्त्र्येण प्रामाण्य समर्थनेपि न तद्विरुध्यत इति। तो पुरुषार्थ ये वाक्यानां पुरुषार्थ विरहिणां तत्र आत्यन्तिक पुरुषार्थः भवति दुःखानाम् आत्यन्तिकी निवृत्तिः परमानन्दस्य प्राप्तिः इति कर्मपरेभ्यः वाक्येभ्यः न प्रतिपाद्यते। तो तेषां प्रामाण्य समर्थनं नास्ति।
अतः पुरुषार्थपर्यवसायिनां वेदान्तानां ब्रह्मणि स्वातन्त्र्येण प्रामाण्य समर्थनम् अत एव विरोधः नास्ति। कथं नास्ति? यतो यन्न दुःखेन संभिन्नं न च ग्रस्तमनन्तरं किं तत्सुखं स्वर्गीयं तत्सुखं स्मृतं कचित् वाक्यं वर्तते। यन्न दुःखेन संभिन्नं, ये सम्पूर्णं भवता स्मर्यते? यन्न दुःखेन संभिन्नं न च ग्रस्तमनन्तरं। एवं विधः स्वर्गस्य दुःखं स्वर्गः अपि पुरुषार्थ एव। पुरुषार्थ रूप ब्रह्मबोधकानां वेदान्तानां धनार्थिनं प्रति महामेरुगत यथेष्ट ग्रहणार्थ जाम्बूनदोपदेश तुल्य न्यायात् न्यायतापत्या पुरुषार्थ पर्यवसायकत्वात् संभवात्। ये महामेरुगते वेदान्त धनार्थिनां कश्चित् धनाभिलाषः तं कश्चित् एवम् उपदिशेत् चेत् कि भो त्वया मेरुपर्वते गत्वा तत्र बहु जाम्बूनद देशे तत्र बहु सुवर्णं प्राप्स्यते। तो तद्वत् इहापि पुरुषार्थ रूप स्वयं पुरुषार्थ रूप ब्रह्मबोधकानां वेदान्तानां पुरुषार्थ पर्यवसायकत्वात् संभवात् एवं संभवति। तो कथम् एवम् उच्यते भवता यत् वेदान्तवाक्यानि ब्रह्मणि स्वातन्त्र्येण वेदान्तवाक्यानि एव पुरुषार्थ पर्यवसायिनः न तु क्रियापराणि वाक्यानि। पुरुषार्थ पर्यवसायकत्वात् तथा जैमिनिना देवता वा प्रयोजयेद अतिथिवद् भोजनस्य तदर्थत्वात् देवता वा प्रयोजयेत् तत्र इति सूत्रेण यथा अतिथिपूजात्मकम् आतिथ्यम् अतिथिप्रीत्यर्थं सदतिथि प्रधानम् एवं देवपूजात्मकं यजनम् अपि देवता प्रीत्यर्थं सद्देवता प्रधानं तेनैव च प्रीता देवता फलदात्री इति पूर्वपक्षं कृत्वा अपि च अपिवा शब्दपूर्वकत्वात् यज्ञकर्म प्रधानं स्यात् गुणत्वेन देवता श्रुति इति सूत्रेण नवदेवता न देवता प्रधानं यजनं तदेवा पूर्वद्वारा फलजनकं न तो हविषा प्रीता देवता तस्यास्तु द्रव्योद्देश्यतया यागोपसर्जनत्वेन एव श्रुतिः इति सिद्धान्तम् अविधाय अतिथौ तत्प्रधानत्वम् अभावः कर्मणि स्यात् तस्य प्रीति विधानत्वात् इति सूत्रेण आतिथ्य वैषम्यं यजने दर्शितम्। ये अधिगतम् अस्य तात्पर्यम्। अनेन सूत्रेण न देवता प्रधानं यजनं तदेव अपूर्वद्वारा फलजनकं न तो हविषा प्रीता देवता तस्यास्तु द्रव्योद्देश्यतया यागोपसर्जनत्वेन श्रुतिः इति सिद्धान्तम् अविधाय अतिथौ तत्प्रधानत्वम् अभावः कर्मणि स्यात् प्रीतिविधानत्वात्। तद् प्रीतिविधानं यथा अतिथयः सत्कृताः भोजिताः प्रसन्नाः भवन्ति तद्वत् देवतासु अपि योजनीय इत्यस्य अभिप्रायः। न तु उभयोः विप्रतिपत्तो हविषा नियम्येत कर्मणस्तदुपाख्यत्वात् इति जैमिनि इति सूत्रेण इन्द्रपुरोडाशेषु पुरोडाशरूप हविस्सामान्याद् आग्नेय यागविध्यन्तः न तु इन्द्ररूपदेवता सामान्यात् सान्नाय्य यागविध्यन्तः। ये सान्नाय्य किं भवति? सान्नाय्य यागविध्यन्तः सम्यक् सान्नाय्य नाम कश्चित् यागः भवति। सान्नाय्य नाम यागः भवति तद्विध्यन्तः इंद्ररूप देवता यत् पुरा यत् प्रोक्तं देवता प्रीयते तथा कर्तव्यम्। कर्मणि तु नास्ति प्रीतिविधानं यथा देवता प्रीयते तथा कर्म कर्तव्यम् इति अतो न देवता प्रधानं यजनम्। मीमांसकानाम् कस्मिंश्चित् मते यजनं देवता प्रधानं न भवति। यज्ञ तत्कर्म एव अदृष्टादि अपूर्वादि द्वारेण फलं प्रयच्छति, फलं तस्य फलति।
अनेन सूत्रेण पुरूडाशादिषु विप्रतिपत्तौ अच्छा तथा कर्तव्यम् अतो न देवता प्रधानं यजनम् इति तथा विप्रतिपत्तौ हविषा नियम्येत कर्मणस्तदुपाख्यत्वात् देवता प्रधानं यजनं नास्ति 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 केषाञ्चित् मते तेषाञ्चित् अतिथौ तत्प्रधानत्वम् अभावः कर्मणि स्यात् इति तस्य प्रीतिविधानत्वात् कर्मणि तो नास्ति प्रोक्तं सद्देवता प्रधा तेनैव प्रीताः अतिथियज्ञे आतिथ्यम् इति अतिथिपूजात्मकम् आतिथ्यम् अतिथिप्रीत्यर्थं सदतिथि प्रधानम् एवं देवता पूजनात्मकं यजनम् अपि तत्र यथा आतिथ्ये यज्ञे यथा अतिथयः प्रीता भवन्ति तद्वत् यज्ञादिभिः देवता अपि प्रीता भवन्ति सूत्रेण आतिथ्यवैषम्यं यजने दर्शितम् अतिथिभ्यः भिन्नं देवता प्रीतिः तस्य देवतानां तत्र देवता प्रीतिः प्रधानं नास्ति अतो न देवता प्रधानं यजनम् तथा हविस्त्यागरूप यागकर्मणो हविषी उपलभ्यमानत्वात् हविरिः त्यज्यमानं दृश्यते देवता प्रत्यक्षैव परं यागोद्देश्येति प्रतिपाद्ययागस्य देवता साधन रूपत्वात् देवता एव प्रसन्ना फलदात्री प्रधानभूता इति तत्सामान्यं हविस्सामान्यात् बलीय इति शंका निराकरणार्थं सूत्रितं गुणत्वेन देवता श्रुतिः इति बादरायणेन तु फलमत उपपत्ते इति सूत्रेण परमेश्वर अत एतावता अच्छा आराधना आराधना आराध्य विषयः अत्र देवताराधना स्वरूप हविः सामान्याद् आग्नेय यागविध्यन्तः आग्नेययागविध्यन्तः न तु इन्द्ररूप देवता सामान्यात् अन्नाय्य यागविध्यन्तः हवित्यागरूप यागकर्मणो हविषि उपलभ्यमानत्वात् हविरिः त्यज्यमानं दृश्यते तो हविः त्यज्यमानं देवतामुद्दिश्य हविः त्याज्यते देवतात्व प्रत्यक्षैव परं यागोद्देश्य इति प्रतिपद्यागस्य देवता साधन रूपत्वात् देवतैव प्रसन्ना फलदात्री प्रधानभूता प्रतिपद्यागे तस्य देवतायाः साधन रूपत्वात् देवता एव प्रसन्नाः यदानीं देवता एव इदानीं प्रसन्ना भवति सा एव देवता फलं प्रयच्छति प्रधानभूता देवता यत् पुराणेन प्रोक्तं न देवता प्रधानं यजनम् इति तस्यात्र मीमांसा भवति तत्सामान्यम् अभिसामान्यात् बलीय इति शङ्कानिराकरणार्थं सूत्रितं तत्सामान्यम् अभिसामान्यात् बलीय देवता न देवता प्रधानं यजनम् इति विप्रतिपत्तो हविषा नियम्येत कर्मणस्तदुपाख्यत्वाद् इति सूत्रेण अग्रे यद् वक्ष्यति तत् शङ्कानिराकरणार्थं सूचितम् गुणत्वेन देवता श्रुतिः इति बादरायणेन तु फलमत उपपत्तेः सूत्रेण परमेश्वराराधनरूपतया सर्वं कर्म परमेश्वर प्रधानं तत्तत् कर्माराधित परमेश्वरादि एव फलं नापूर्वव्यापारात् कर्मण इति समतं उक्त्वा धर्मं जैमिनीरत इति सूत्रेण कर्मैव अपूर्वद्वारा फलदायकम् इति जैमिनीमतं पूर्वपक्षं निर्दिश्य पूर्वं तु बादरायणो हेतुव्यपदेशात् इति सूत्रेण परमेश्वर एव कर्मफलदाता स एव भूतिं गमयति इत्यादि कर्मभिः देवता नास्ति वायुवात् भिन्न देवता नास्ति हेतुफलव्यपदेशात् क्षणविनाशिनः कर्मणः फलजनने द्वाराकांक्षायां वाक्यशेषार्पितां देवता प्रीतिम् अपहाय द्वारान्तरकल्पनायोगात् इति जैमिनीमत प्रतिक्षेपयुक्तिप्रदर्शनेन स्वमतं निर्धारितं केन बादरायणेन जैमिनीमतं निरस्तम् जैमिनीमते देवता एव फलरूपेण
न कर्म एव फलरूपेण कर्मे फलरूपेण। कपूर्वं जनयित्वा फलं फलति इति मतम् अत्र निरस्तम्। फलमत जैमिनेः न फलमत सूत्रं किमासीत्? उपपत्ते उपपत्तेः। फलमत उपपत्तेः धर्मं जैमिनिरत एव। सूत्रस्य कठोपनिषद्भाष्ये आस्तिक्यं भगवता भाष्यकारेण अस्ति कर्मफलम् इति विश्वासः आस्तिक्यम्। भङ्ग्या अस्ति कर्मफलदाता ईश्वरः इत्यपि तत्र सूचितं भवति। न हि तावता ब्रह्मविचारस्य धर्मविचारो नियतसामग्रीरूपतया पूर्ववृत्तो लभ्यते। उपपद्यतां वा कशास्त्रं किम् एवं परस्परविरुद्धार्थयोः कथमैकशास्त्र ऐकशास्त्रियम् उपपद्यते। तत्र विरुद्ध अर्थे विरोधः समायात्। ज्ञानकर्मसमुच्चयः तत्र कर्मणा कर्मस्य बन्धहेतुत्वात् ज्ञानस्य मोक्षहेतुत्वात् उभयोः ब्रह्मविचार धर्मविचारयोः उत्तरपक्षः परस्परविरुद्धार्थयोः कथमैक्यशास्त्र्यम् उपपद्यते। उपपद्यतां वा कथञ्चित् ऐक्यशास्त्र्यं किमत्र तदुपपादनस्य फलं भवतु नाम ऐक्यशास्त्र्यं किन्तु तस्य फलं किं भविष्यति तच्च विचार्यताम्। न हि तावता ब्रह्मविचारस्य धर्मविचारो नियतसामग्रीरूपतया पूर्ववृत्तो लभ्यते। ब्रह्मविचारस्य नियतसामग्रीरूपतया पूर्ववृत्तः धर्मविचारः न उपलभ्यते। किन्तु वेदे अत्र विशिष्टाद्वैतिनां मते विमन्ये धर्मविचारस्य पूर्ववृत्ततया येषां विशिष्टाद्वैते पूर्वमततया धर्मविचारस्य धर्मविचारस्य पूर्ववृत्तत्वम् एव ब्रह्मविचारः पूर्ववृत्तः उपलभ्यते। किन्तु वेदे पूर्वापरभोगव्याख्यानतया तयोः पौर्वापर्यनियममात्रं लभ्यते। तावती अर्थज्ञानपर्यन्तेन अध्ययनविधिना कृत्स्नस्वाध्यायार्थज्ञानार्थतया आक्षिप्तयोः तयोरवश्यकर्तव्यकर्मानुष्ठानोपयोगित्वेन प्रथमं धर्मविचारः तदनन्तरं ब्रह्मविचार इति एवमपि लभ्यते। अर्थज्ञानपर्यन्तेन अध्ययनविधिना धर्मविचारः एव कृत्स्नस्वाध्यायार्थ कृष्ण इत्यनेन साङ्गवेदस्य स्वाध्याय इति पदेन स्ववेदशाखा परिमितस्य अध्ययनं। तत्र स्ववेदशाखामधीत्य अन्यशाखासु छान्दोग्ये भगवता भाष्यकारेण अपि उदाहृतं। शक्त्या अन्यानि ऋगादीनि अपि अभ्यस्य शक्त्या विभवे सति तो तत्र गुरूपसदनम् और पुनः तत्तत् वेद न अपेक्षते। यथा अधीयेत उपनीय इत्यादि वेदम् अध्यापयेत इति तं वेदम् अध्यापयति आचार्यविषयकं यत् अध्यापकत्वं यद् भवति अध्ययने निष्ठापकत्वेन तत्र स्वयम् अध्येतुं शक्यते। शक्त्या अन्यानि ऋगादीन्यप्यभ्यसेत। यतो हि छन्दोग्योपनिषदे एवं प्रोक्तम्। शक्त्या अन्यानि ऋगादीन्यपि अभ्यसेत इति तत्र प्रोक्तं। तद् केशः तत्र कश्चित् प्रत्यवस्थितः यत् येषाम् अध्ययनाधिकारः नास्ति तेपि यदि अन्यान् भिन्नशाखीयान् पठन्ति तत् अविहितम् अध्ययनं स्यात् इति प्रोक्तम् अनेन शिवार्कमुनि दीपिकाकारे। वस्तुतस्तु व्याख्येय पौर्वापर्येण विचार शास्त्रयोः पौर्वापर्य नियममात्रम् अपि न लभ्यते। व्याख्येय अर्थात ब्रह्मसूत्राणां पौर्वापर्य विचार शास्त्रयोः
व्याख्येय पौर्वापर्येण विचारशास्त्रयोः पौर्वापर्य नियममात्रमपि न लभ्यते न लभ्यते इतः इत्यादिवत् अवान्तरपरिच्छेदोऽयं भवता पठ्यते अग्रे तत्र अवान्तरपरिच्छेदार्थोऽयम् आदौ अथातो ब्रह्मजिज्ञासा ब्रह्मजिज्ञासे इत्यारम्भः इति आरम्भः। अवान्तरपरिच्छेदो अवान्तरपरिच्छेदार्थोऽयम् अथवा अथवा धर्मस्य ब्रह्मबोधे हेतुत्वाद् तद्विचारोपयुक्तानां श्रुतिलिङ्गादीनां वेदचोदनार्थवादस्मृत्यादि प्रामाण्यप्रतिपादनादीनां स्मृत्यादि प्रामाण्यप्रतिपादनादीनां च ब्रह्मविचारोपयुक्तत्वाच्च धर्मविचारानन्तरं ब्रह्मविचारः। साधनं विना साध्या साधनं विना साध्य श्मत्तेः ब्रह्मबोधं प्रति धर्मस्य साधनत्वे तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन तपसा अनाशकेन इति श्रुतिरेव भगवती प्रमाणम् न च कर्मणो ब्रह्मबोधसाधनत्वे तदेव विचार्यम् अनुष्ठेयम् किमनेक वेदान्तवाक्यविचारप्रयोजनेन इति वाच्यम्। अच्छा इतः शिवार्गवणदीपिकायां कथयति लोके काव्यालंकार वैद्यकादि वैशिष्य दिषु ऐच्छिकक्रमेण व्याख्यान तदर्थ विचार दर्शनात् आदौ मध्ये वसाने वा अभिमतप्रदेशमात्रे तददर्शनात् च काव्यादौ अलङ्कारे वैद्यशास्त्रे तत्र ऐच्छिकक्रमेण व्याख्यानतः तत्र यथा विमतं व्याख्यानं भवति काव्ये काव्यमधीत्य अलङ्कारम् अलङ्कारम् अधीत्य वा काव्यम् अधीयेत वैद्यकादिषु अपि एवमेव भवति। विचारदर्शनात् अर्थविचारदर्शनात् आदौ मध्ये अवसाने वा अभिमतप्रदेशमात्रे तददर्शनात् च कश्चित् एवं नियमः नास्ति। आदौ अलङ्कारम् अधीत्य काव्यम् अधीयेत काव्यम् अधीत्य वैद्यकम् अधीयेत अध्ययन विद्याक्षिप्त आक्षिप्ततया वैधयोर्वेदार्थ विचारयो काव्यादि अर्थविचारेषु अपि नैच्छिकक्रमः प्रवर्तते किन्तु पांचमिक प्रामाण्यं पांचमिक प्रमाणलभ्य एव प्रवर्तते। पांचमिकं मीन्स पांचमिक प्रमाण प्रत्यक्ष अनुमान आगम। अच्छा प्रत्यक्ष अनुमान आगम अर्थापत्ति पांचमिक प्रमाण लभ्य एव प्राप्यते। नैच्छिक क्रमः न प्रवर्तते किंतु पांचमिक प्रमाण लभ्य एव प्रवर्तते। समिधो यजति तनूनपातं यजति इत्यादि पाठक्रम अनुष्ठानक्रम नियमात्मकतया कृतं पांचमिक प्रमाणम् पांचमिक प्रमाण लभ्य एव प्रवर्तते। क्रमेण वाणीमेति ऋत्वग्नि उपगम्यते। पांचम अध्ययन विधिवाक्यार्थम् अंगीकृत अध्ययन स्वाध्याय संस्कारार्थं पांचमिकम् इति पांचमिक प्रमाणम् क्वचित् ग्रंथान्तरे अवलोक्य प्रत्यक्ष अनुमान आगम प्रत्यक्ष अनुमान आगम उपमानम् प्रमाणादीनाम् अभावः वा अनुपलब्धिः वा
अनुपपत्ति अनुपलब्धि समिधो यजति तनूनपातं यजति इत्यादिषु हि पाठक्रमो अनुष्ठानक्रम नियामकतया कृप्तः क्रमेण वा नियम्येत कृत्वे कत्वे तद्गुणत्वात् इति अधिकरणे तत्र पाठक्रमो न केवलम् अनुष्ठानक्रममात्रनियामकत्वेन अभिसंहितः किन्तु आकाङ्क्षित सर्वदृष्टप्रयोजनार्थत्वेन अत एव पाठक्रम एव अध्ययनक्रमेऽपि नियामकतया अभ्युपगमते। ये केवलं वैदिकेषु मीमांसकेषु एव भवति, अन्यत्र तु अर्थक्रमः पाठक्रमात् बलीयान् भवति इत्येव नियमः। तथा मुख्यप्रवृत्तिक्रमतोऽपि यदि अध्ययनेन अर्थजातं भावयेदिति अध्ययनविधिवाक्यार्थम् अङ्गीकृत्य अध्ययनं स्वाध्यायसंस्कारद्वारा अर्थज्ञानकरणमिष्यते यदि वा क्रमे प्रमीयमाणे हि वेदेन करणात्मना इति कर्तव्यताभागं मीमांसा पूरयिष्यति इति वार्तिकोक्तरीत्याध्ययनसंस्कृतेन स्वाध्यायेन अर्थज्ञानं भावयेदिति तदर्थम् अङ्गीकृत्य स्वाध्यायात् तत्करणम् इष्यते। तस्य ब्रह्मबोधे हेतुत्वात् तद्विचारोपयुक्तानां श्रुतिलिङ्गानां वेदचोदनार्थवाद स्मृत्यादि प्रामाण्यप्रतिपादनादीनां ब्रह्मविचारोपयुक्तत्वाच्च धर्मविचारानन्तरं ब्रह्मविचारः साध्यं धर्मविचारः साधनं ब्रह्मबोधं परिधर्मस्य साधनत्वे अग्रे तपेतम् इत्यादि श्रुतीनाम् उदाहरणं वर्तते। ओम दर्पणदृश्यमान नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिर्बोधभूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। श्रीचरणः अत्र प्रत्यक्ष अनुमान उपमान शब्द इति नैयायिकः प्रत्यक्ष अनुमान उपमान शब्द अनुमान आगम नहीं प्रत्यक्ष अर्थापत्ति आसक्ति अपि प्रमाणं भवति। आसक्ति अनुभवः इति पञ्चमिकः अनुभवः नहीं आसक्तिः अपरः भवति ऐतिह्यं यद्वा अनुपलब्धिः येषु त्रिषु कश्चित् अन्यतमः अत्र विप्रयतम् अस्य शिवार्कमणिदीपिकाकारस्य अप्पय्यदीक्षितमहाभागस्य। ओम नारायण। नारायण इमे दिवाकर जी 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 स्वामी चरण इमे सूच्यन्ते किं नाम रामसलाही जी तेऽपि पाठे उपतिष्ठन्तु। जी चतुःपञ्चसु विचारः सम्यक् भवति। जी कथयामि। चले